लयश्च वा अनन्तमे अमृतन्तमे यक्ष्मन्तमे नामयच्चमे दीपारश्चमे दीर्घायुक्तन्तमे मित्रन्तमे भयन्तमे सुगन्तमे सैरन्तमे सुषातमे सुदरन्तमे ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमन्यव उतोदशवे नमः नमस्ते सुधन्वने बाहुभ्यामृते नमः या शिवतमा शिवं बभूवते तनः शिवातरुजातवतया रुद्रमुदया या ते रुद्रशिवातनोरघोरापापकासिनी तया नस्तवासन्तमया गिरिसन्ताभिजागसीः यामशङ्गिरिसन्तहस्ते भृशस्तवे शिवाङ्गिरित्रताङ्गुरमाहिगुंसे पुरुषं जगतो शिवेन वचसा गिरिसाक्षावदामसे यथा नः सर्वमिज्जगरे क्ष्मगुं सुपनासतो अध्यवोदितवत्ता प्रथमो तैजोऽभिषगो अहेकुशसर्वाण्यम्भेन सर्वाश्रयानुधान्यः असो यस्ताम्रो आरोणवतो भृस्वमङ्गलः ये चेमागं रुद्राभितो दिक्षश्रुता सहस्रशो वैशाखं हेरयीमहे असंयो वसर्पदैरक्रीवो विलोहितः उतेनं गोपादृशन्नदृशन्नदहार्यः उतेनं विश्वाभूतानि सदृष्टो मुरयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेधिषे अथो ये सुसत्त्वानो हन्तेभ्यो करं नमः प्रमुन्दु धन्वनस्त्वमभिवरात्मयोर्जां याचते हस्तशुवः पराता भगवोप अवरुच्यधनुस्त्वगुं सहस्राक्षशते दधेनिशेषल्यानां मुखा शिवोरसुमनाभव विद्यन्धनकवर्दिनो विजोपाणवागं उत अनेधन्नस्येषव आभरस्य शङ्गितिः याते हेतुर्मेघुष्टमहस्ते उभोवते तनः ते आस्मान् विश्वदस्त्वयक्ष्मया विर्भुज नमस्ते स्वायुधाजाना तथा दृष्णवे उभाभ्यां ते नमो बाहुभ्यां तव धन्वने परते धन्वनो हेतुरस्मान्नक्तविश्वरः अथो यस्तवारेऽस्मिन्नधे हितौ नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपते नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनाम्बते नमो नमः सस्मिञ्जनाय सुचेमदेवतेनाम्बते नमो नमः बभ्रुजाय व्याधेन्नानाम्बते नमो नमो हरिकेशायोपवीतने पुष्टानाम्बते नमो नमो भवस्य हेचे जगदाम्बते नमो नमः रुद्राय ऋताविने क्षेत्राणाम्बते नमो नमः सूताय हञ्जाय वनानाम्बते नमो नमो रोहिताय स्तवते वृक्षाणाम्बते नमो नमो वन्दने वाणिजाय कक्षाणाम्बते नमो नमो भुवन्तये वालिवस्वता योषधीनाम्बते नमो नमो उच्चेर्घोषाय कुन्देते वत्तीनाम्बते नमो नमः कृष्णवीता यथावते सत्वनाम्बते नमः नमः सहमानाय व्याधिनीनाम्बते नमो नमः गुहाय शङ्गिने सेनानाम्बते नमो नमो शङ्गिनाय शङ्गते तस्कराणाम्बते नमो नमो वञ्चते परिवञ्चते स्तादूनाम्बते नमो नमो विजेरवे प्रजरायारण्यानाम्बते नमो नमः सकादिभ्यो दीघागं सद्भ्योमुष्टनाम्बते नमो नमो समुद्भ्यो नक्तञ्चरद्भप्रकन्दानाम्बते नमो नमो विष्णुशने गिरिजराजकवञ्चानाम्बते नमो नमः ऐषमद्भ्यो तन्वायुभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्चयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विघ्नतेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो ईश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः कुन्दिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शत्रुभ्यो धर्मकृभ्यश्च वो नमो नमो प्रयुभ्यश्चरिभ्यश्च वो नमो नमः श्वभ्यश्चरिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च वियुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीधिष्टवाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च आजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्जाय च संज्ञाय च नमः स्रोदस्याय च दीप्ताय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वभ्याय च प्रजसर्याय च नमो जान्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च अशुरधाय च नमः शूराय च
त्वभिन्दते च नमो वर्मिणे च वरोधने च नमो बिल्मने च कवचने च नमः श्रताय च सुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्टवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषधिमते च नमस्तेक्ष्णेशवेताय धने च नमः स्वाधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वेशन्ताय च नमः कूप्याय च वक्ष्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो युद्रजाय च तस्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हरों हर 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 नमः सोमाय च भद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो वेदधाय च दूरे वधाय च नमो हन्ते च हरियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च योभवे च नमः शङ्कराय च मयोस्कराय च नमः शिवाय च शिवतराय च नमस्तेभ्याय च पूज्याय च नमः पार्याय च राज्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च राज्याय च नमः षष्ठाय च खेन्याय च नमस्य गच्छाय च प्रभाष्याय च नमः निन्द्याय च प्रवृत्ताय च नमः शिवंसुराय च क्षयनाय च नमः प्रवर्तने च कुलस्थय च नमः गोष्ठ्याय च पृष्ठ्याय च नमः स्थलज्याय च ज्येष्ठ्याय च नमः कार्त्याय च नमः परेष्ठाय च नमः हरदय्याय च वेश्याय च नमः पाकं सौर्याय च नमः च नमः शिष्टाय च हरित्याय च नमो लोक्याय च लोक्याय च नमः ऊर्ण्याय च सूर्याय च नमः पन्याय च पन्नसज्जाय च नमो ब्रह्माणाय च विद्धरे च नमः आखिरते च प्रखिरते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यो